वयं गतवर्गे 5 श्लोकान् पठितवन्तः। इदानीं 6 श्लोकं वयं पठामः। तत्र प्रथमं श्लोक पठनं कुर्मः। द्वौ भूतसर्गौ लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। सर्वे मिलित्वा पठित्वा पश्यामः। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। पदच्छेदः अस्ति द्वौ भूतसर्गौ लोके अस्मिन् दैव लोकेऽस्मिन् दैव लोके अस्मिन् दैवः आसुरः एव च दैवः विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु। द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। पदार्थः भूतसर्गौ भूतानां समुदायः लोके लोके इत्येव अस्मिन् अस्मिन् दैव दैवगुणयुक्तः देवगुणयुक्ताः असुरः असुरगुणयुक्तः एव च दैवः दैवगुणः विस्तरशः विस्तृतं प्रोक्तः कथितम् आसुरम् आसुरगुणः पार्थ अर्जुन मे शृणु। इदानीं शृणोतु इति। पदानाम् अर्थः सामान्यः एव। अत्र यदस्य अन्वयः पार्थ अस्मिन् लोके भूतसर्गौ द्वौ एव दैवः च आसुरः दैवः आसुरः च इत्यर्थः। दैवः विस्तरशः प्रोक्तः आसुरं मे शृणु। दैवो द्वौ भूतसर्गौ तत्र द्वयं किम् अस्ति? एकं दैवः अन्यत् आसुरः। तत्र देवगुणयुक्तानां विषये विस्तरशः मया उक्तम्। अधुना आसुरगणयुक्तानां विषये वदामि इति
अर्थः। पश्यतु, सामान्यतया तस्य तात्पर्यं किमस्ति? अर्जुन, अस्मिन् लोके भूतानां विभागः द्वयं वर्तते, दैवः आसुरः च इति। एतावता दैवगुणः मया विस्तारतः कथितः, इत्युक्ते विस्तरशः उक्तः। इदानीम् आसुरगुणस्य विषये शृणोतु। तत्र विशेषतया किमपि नास्ति, इत्युक्ते दैवगुणयुक्ते उक्तं, तस्मात् आसुरगुणयुक्ते इदानीम् असुरगुणाः के इति इदानीं वदामि इति भगवान् वदति। तत्र भाष्ये किं कथयति इति पश्यामः। द्वौ हि द्विसङ्ख्यातौ, द्वौ इत्युक्ते द्वयं, संख्याद्वयम् इति अर्थः इति वदति। प्रथमं द्वौ हि द्विसङ्ख्यातौ, तत् किं किम् इति वदति? भूतसर्गौ इत्युक्ते भूतानाम् इत्युक्ते अत्र मनुष्याणां, सर्गौ तेषां सृष्टिमध्ये, मनुष्याणां मध्ये, तदेव भूतसर्गौ इत्युक्ते मनुष्याणां गणे मनुष्यसर्गौ इति शाङ्करभाष्ये। सृज्येते इति सर्गौ, सर्गौ इति किमर्थं? तत्र पदप्रयोगः इति वदति। सृज्येते इति कारणेन सर्गौ। भूतानि एव सृज्यमानानि दैवासुरसम्पत् द्वयः युक्तानि, द्वौ भूतसर्गौ इति उच्यते। तत्र शाङ्करभाष्ये अपि तदेव वदति। द्विविधं भवति सृज्येते इत्युक्ते सृष्टिः भवति। कथं? सर्गे द्विविध सृष्टिः भवति। द्वौ कौ देवाः असुराः इति, तादृश प्रकृतियुक्ताः इति वदति। द्वौ अपि मनुष्यगणे एव भवतः इत्यपि वदति। अनन्तरं भाष्ये वदति, द्वयाः वै प्रजापत्या देवाश्चासुराश्च इति श्रुतेः बृहदारण्य उपनिषत् मध्ये एतद् वाक्यमस्ति, इत्युक्ते श्रुतिवाक्यमस्ति इति प्रमाणरूपेण शाङ्करभाष्ये दत्तमस्ति। किं तद्? द्वयाः वै प्रजापत्या देवाश्चासुराश्च लोके अस्मिन् संसारे इत्यर्थः। सर्वेषां द्वैविध्योपपत्तेः। प्रजापतिः यः अस्ति तस्य सृष्टिमध्ये द्विविधं भवति, एकं देवाः, अन्यत् असुराः इति श्रुतिप्रमाणमस्ति। कुत्र अस्ति? बृहदारण्यक उपनिषत् मध्ये अस्ति। अस्मिन् लोके संसारे सर्वविध सृष्टिं वयं पश्यामः चेत् युक्तिपूर्वं वयं यदा तस्य विवरणं पश्यामः तद्विविधं भवति। दैविकगुणयुक्ताः, आसुरिकगुणयुक्ताः इति द्विविधं भवति। अनन्तरम् अपि भाष्ये वदति, कौ तौ भूतसर्गौ इति उच्यते। प्रकृतौ एव दैव आसुर एव च। कौ तौ भूतसर्गौ इति उच्यते। कौ एतादृश द्वौ भूतसर्गौ, दैविकम् आसुरिकम् इति द्विविधम् इति विवरणं करोति। उक्तयो एव पुनरनुवादे प्रयोजनम् आह। किमर्थं पूर्वम् उक्तं पुनः वदति इति
विवरणं करोति। एतत् सर्वं पूर्वमुक्तमेव खलु, पुनः किमर्थं वदति? तस्य प्रयोजनं किम् इति भगवान् विवरणं करोति। दैवो भूतसर्गः अभयं सत्त्वसंशुद्धिः इत्यादिना विस्तरशो विस्तारप्रकारैः प्रोक्तः कथितः, न तु आसुरो विस्तरशः इति। अतः तत्परिवर्जनार्थम् आसुरं पार्थ मे मम वचनात् उच्यमानं विस्तरशः शृणु अवधारय। एवं भाष्ये वदति। किं वदति? अभयं सत्त्वसंशुद्धि इत्यादि श्लोकैः दैविक गुणानां विषये सविस्तरम् उक्तम्, किन्तु आसुरं यदस्ति तादृश स्वभावाः तस्य विस्तारः न कृतः। तत् इदानीं वदिष्यामि। किमर्थं तद् वदति? आसुरविषये अस्माभिः किमर्थं ज्ञातव्यम्? तत् भगवतः वाक्याद् एव वयं शृणुमः चेत् तादृशानि कार्याणि अस्माभिः न करणीयानि। अस्माकम् आचरणे तादृशस्वभावाः सन्ति चेत् ततः अस्माभिः परिवर्तनं कर्तुं शक्यते। तदर्थम् एतादृशस्वभावाः अपि लोके सन्ति इति भगवान् अत्र वदति। अग्रिमश्लोकेषु तस्य विस्तरशः तद् वदति इत्यर्थः। अनन्तरम् अध्याय परिसमाप्ते आसुरी संपत्प्राणि विशेषत्वेन प्रदर्श्यते। प्रत्यक्षीकरणेन च शक्यते अस्याः परिवर्जनं कर्तुम् इति। एतस्य अध्यायस्य अन्तिम श्लोकपर्यन्तम् आसुरप्रकृति किम् इति विवरणं करोति। किमर्थम् एतद् वदति? प्रत्यक्षं भवति चेत्, एतत् सर्वम् अवगच्छामः चेत् तान् वयं त्यक्तुं शक्नुमः, वर्जयितुं शक्नुमः। किमर्थम् आसुरी प्रकृति किम् इति विस्तरशः अत्र वदति इत्युक्ते, तादृश स्वभावान् वयं जानीमः चेत् तस्य उपेक्षां वयं कर्तुं शक्नुमः, तस्य वर्जनं वयं कर्तुं शक्नुमः। आसुरी प्रकृति अस्मासु अस्ति वा इति अवलोकनं कर्तुं शक्नुमः। तदर्थं तस्य निर्मार्जनं वयं कर्तुं शक्नुमः। तदर्थमेव आसुरी प्रकृति किम् इति विस्तरेण अध्यायं पूर्णम् इतः परिसमाप्तिपर्यन्तं वदति इति शाङ्करभाष्ये भगवता उक्तमस्ति। एतदेव एतस्य शाङ्करभाष्यमस्ति। तत्र विशेषतया किमपि नास्ति। किमर्थम् आसुरी प्रकृति इति यदस्ति तस्मिन् विषये किमर्थं विस्तारं करोति इति अस्मान् बोधयति। किमर्थं विस्तारं करोति? अस्माकं स्वभावे तादृश स्वभावाः सन्ति चेत् तस्य वर्जनं करणीयम्। तत् किं किं वयं वर्जयामः? अस्माकं जीवने तस्य वर्जनेन अस्माकं प्रगतिः भवति। इत्युक्ते आसुरीं प्रकृतिं वयं वर्जयामः चेत्, त्यजामः चेत् अस्माकम् अन्तरङ्गे ईश्वरीय प्रकृति, दैविक प्रकृतिः अस्मासु भवति। दैविक प्रकृति किं किं? तस्य के गुणाः?
तत् कथम् अवगन्तुं शक्नुमः इत्यादि पूर्वश्लोकेषु उक्तमस्ति। इतः परम् आसुरीं प्रकृतिं वर्णयामि इति उक्त्वा भगवान् अग्रिमश्लोकं वदति। वयमपि अग्रिमश्लोकं पश्यामः। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च निवृत्तिं च जनान विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते। श्लोकं पठितुं शक्नुमः इति चिन्तयामि। पदच्छेदः कथं भवति? प्रवृत्तिं च निवृत्तिं च जनाः न विदुः आसुराः। प्रवृत्तिं च निवृत्तिं च जनाः न विदुरासुराः। विदुः आसुराः न विदुः आसुराः। न शौचं न अपि च आचारः चाचारो इति अस्ति किल। च आचारो इत्युक्ते न शौचं न अपि च आचारः न सत्यं तेषु विद्यते इति पदानि। प्रवृत्तिं च प्रवृत्तिः अस्माकं प्रवृत्तिः अथवा ततः निवृत्तिः। निवृत्तिं च निवृत्तिः च प्रवृत्तिः वा भवतु निवृत्तिः वा भवतु। जनाः इत्युक्ते मनुष्याः न विदुः न जानन्ति। आसुराः असुरस्वभावयुक्ताः न शौचं न शुद्धिः न अपि च इत्येव आचारः श्रेष्ठः आचारः न सत्यं न सत्यभाषणं तेषु विद्यते। तेषु किं किं न विद्यते? येषाम् आसुरिक प्रकृतिः अस्ति तेषु किं किं न भवति इति भगवान् वदन् अस्ति। एकमेकं स्वीकृत्य वयमपि पश्यामः। अन्वयः कथं भवति? आसुराः जनाः प्रवृत्तिं च निवृत्तिं च न विदुः तेषु न शौचं न आचारः च न सत्यम् अपि विद्यते। एतेषु एतत् किमपि नास्ति इत्यर्थः। आसुराः जनाः प्रवृत्तिं च निवृत्तिं च न विदुः तेषु न शौचं न आचारः च न सत्यम् अपि विद्यते। तेषु सत्यं नास्ति, शौचं नास्ति, आचारः नास्ति इति अत्र उक्तवन्तः। तात्पर्यं किम् अस्ति? आसुरगुणयुक्ताः किं समीचीनं कर्म किम् असमीचीनं कर्म इति न जानन्ति। अतः तेषु शुद्धिः सत्यम् उत आचारः न विद्यते। तेषु न विद्यते इति करणीयं। तत्र अतः तेषु शुद्धिः नास्ति, सत्यम् उत आचारः
विद्यते इति अस्ति, न विद्यते इति नकारम् अपि योजयतु। एतत् सर्वं तेषु न भवति इत्यर्थः। प्रवृत्तिं च निवृत्तिं च जनान् अविदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते। आसुर प्रकृति येषां भवति ते किं करणीयं किं न करणीयं तस्मिन् विषये प्रवृत्ति अथवा निवृत्ति तस्मिन् विषये तेषाम् अवगमनं न भवति। तेषाम् आचारः न भवति, शुचित्वं न भवति, सत्यसन्धता न भवति। एतादृशं सामान्यतया अर्थमुक्तवन्तः। भाष्ये किम् उक्तम् इति पश्यामः। प्रवृत्तिं च, प्रवृत्ति इत्युक्ते प्रवर्तनम् इति दत्तमस्ति। यस्मिन् पुरुषार्थसाधने कर्तव्ये प्रवृत्तिः, पुरुषार्थ संपादनार्थमेव प्रयत्नः करणीयः। धर्म अर्थ काम मोक्षादिकं तदेव पुरुषार्थं, तदर्थं प्रयत्नः करणीयः। किन्तु प्रवृत्तिं च, प्रवर्तनं, तेषां प्रवर्तनम्, आसुरिकप्रकृतियुक्तानां प्रवर्तनं कथं भवति, कथं न भवति? यस्मिन् पुरुषार्थसाधने कर्तव्ये प्रवृत्तिः तां निवृत्तिं च तद्विपरीताम्। एतद् द्वयमपि येषां पुरुषार्थप्राप्ति कर्तव्यनिमित्त प्रवृत्तिः तद् विपरीत प्रवृत्तिः, तत् विपरीत प्रवृत्ति इत्युक्ते निवृत्ति निमित्तं कीदृश प्रवृत्तिः भवति तद्। एतेषां मध्ये आसुरिक प्रकृतीनां मध्ये किं भवति? अनर्थहेतु कारणेन यद् यद् त्यक्तव्यमस्ति, उपेक्षा करणीया, तत्सर्वं ते न अवगच्छन्ति इति वदति। इत्युक्ते भाष्यं पश्यामः। प्रवृत्तिं च इत्युक्ते प्रवर्तनं, तेषां प्रवर्तनं यस्मिन् पुरुषार्थसाधने कर्तव्ये प्रवृत्तिः तां निवृत्तिं च तद्विपरीताम्। यस्मात् अनर्थहेतोः निवर्तितव्यं सा निवृत्तिः तां च जनाः आसुराः न विदुः न जानन्ति। ते न विदुः इत्युक्ते न जानन्ति, न अवगच्छन्ति। किं किं न अवगच्छन्ति? प्रवृत्तिमपि न अवगच्छन्ति, निवृत्तिमपि न अवगच्छन्ति। किं करणीयम् इत्यपि न अवगच्छन्ति, किं न करणीयम् इत्यपि न अवगच्छन्ति। इत्युक्ते किं कर्म आचरणीयम् इत्यपि ते न जानन्ति, किं न करणीयम् इत्यपि ते न अवगच्छन्ति। अनन्तरम् अपि भाष्ये अस्ति, न केवलं प्रवृत्तिनिवृत्ति एव ते न विदुः। केवलं प्रवृत्तिविषये अथवा निवृत्तिविषये न जानन्ति इति न शौचं न अपि आचारो न सत्यं तेषु विद्यते। किं किं तेषां नास्ति? शौचं न भवति तेषां, शौचम् इत्युक्ते शुद्धिः। अनन्तरम् आचारः, आचारान् ते न पालयन्ति अथवा ते न अवगच्छन्ति, अथवा सत्यम् अपि तेषु न विद्यते। अशौचाः अनाचाराः मायाविनः अनृतवादिनाः हि असुराः इति तस्य अर्थरूपेण भाष्ये वदति। ते कीदृशाः भवन्ति? शुद्धिविहीनाः अशौचाः भवन्ति ते, अथवा अनाचाराः, आचारसहितजीवनं न कुर्वन्ति, अनाचारजीवनं कुर्वन्ति। मायाविनः अनृतवादिनः ते सर्वदापि असत्यमेव कथयन्ति, सत्यस्य मूल्यं ते न अवगच्छन्ति।
ते सर्वे आसुरा प्रकृतियुक्ताः। इत्युक्ते सामान्यतया कः अर्थः? आसुरप्रकृतियुक्ताः किं करणीयं किं न करणीयम् इति न जानन्ति। इत्युक्ते प्रवृत्तिविषये अपि तेषां ज्ञानं नास्ति, निवृत्तिविषये अपि न विदुः, ते न जानन्ति। न केवलं तावत्, तेषां मध्ये शुचित्वम् अथवा सदाचारः अथवा सत्यसन्धता एतत् किमपि न भवति। ते शुद्धिहीनाः भवन्ति, दुराचारयुक्ताः भवन्ति, अथवा असत्यवादिनः भवन्ति। ते आसुरिकप्रकृति इति वदति। एतत् वयं किमर्थं पठामः? एतत् श्लोकं वयम् एतं श्लोकं पठित्वा वयं चिन्तयामः, अस्माकं स्वभावे एतत् सर्वम् अस्ति वा? वयम् असत्यं वदामः वा? स्वाभाविकतया वयं द्रष्टुं शक्नुमः केचन जनाः कीदृशाः सन्ति। असत्यकथनं तेषां स्वभावः भवति। इत्युक्ते सत्यकथनार्थं प्रयत्नः करणीयः, तादृशशीलः आवश्यकः। नो चेत् किं भवति? सर्वत्र अनावश्यकरीत्या सर्वदापि असत्यं वदन्ति ते केचन जनाः। ते आसुरिकप्रकृतियुक्ताः इति अवगच्छन्तु। तद् आसुरिकप्रकृति एव, अन्येषां विषये न। अस्माकं कथनम् अस्माभिः चिन्तनीयम्। अहं यदा सम्भाषणं करोमि, अहं यदा अन्यैः सह व्यवहारं करोमि, यदा अहं कार्याणि वदामि, अहम् असत्यं वदन्नस्मि वा? अहम् असत्यं वदामि चेत् मयि आसुरिकप्रकृतिः एव अस्ति। अथवा किं कर्म करणीयं किं कर्म न करणीयम् इत्यादि अहं सम्यक् जानामि वा? अथवा शुचिः इति मयि अस्ति वा? का शुचिः? वाक्शुद्धिः, मनःशुद्धिः, सर्वविषयेषु मम शुद्धता अस्ति वा? आचाराणां पालनम् अहं करोमि वा? अहम् आचारपालनं न करोमि, अथवा शुद्धिविषये मम चिन्तनं नास्ति, अथवा असत्यमहं वदामि, सत्यनिष्ठा नास्ति, एवं सर्वं मम स्वभावे अस्ति चेत्, यदा वयम् अस्मान् स्वयम् उपविश्य अवलोकनं कुर्मः, पठामः, तस्मिन् सन्दर्भे अस्माकं स्वभावे एतादृशकार्याणि सर्वं वयं पश्यामः। इत्युक्ते असत्यकथनम्, अशौचम् इत्युक्ते शुद्धि नास्ति इति स्वभावः, अनन्तरम् अस्माकम् आचारविहीनता, एतत् सर्वं भवति चेत् किं करणीयं किं न करणीयम् इत्यपि वयं न अवगच्छामः। तादृश स्पष्टता नास्ति इति भवति चेत् आसुरिकप्रकृतिः अस्ति इति वदति। एकवारमपि शाङ्करभाष्यं पठामि, पश्यतु। प्रवृत्तिं च प्रवर्तनम् इति अर्थः। यस्मिन् पुरुषार्थसाधने कर्तव्ये प्रवृत्तिः तां निवृत्तिः च तद्विपरीतां यस्मात् अनर्थहेतोः निवृत्तितव्यं सा निवृत्तिः तां च जनाः असुराः न विदुः न जानन्ति। असुरजनाः तत् न अवगच्छन्ति इत्यर्थः। इत्युक्ते पुरुषार्थनिमित्तं किं करणीयम् अथवा कुत्र कुत्र निवृत्ति प्राप्तव्या इत्यादि कार्याणि ते न अवगच्छन्ति। अनन्तरं किं वदति? न केवलं प्रवृत्तिनिवृत्ति एव ते न विदुः, न शौचं न अपि च आचारो न सत्यं तेषु विद्यते। अशौचाः, अनाचाराः, मायाविनः, अनृतवादिनः हि असुराः किंच इति उक्त्वा अग्रिम तेषां स्वभावविषये वदति। किं वदति?
प्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्। सर्वे श्लोकं पठन्तु। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्। तस्य पदच्छेदः कः भवति? असत्यम् अप्रतिष्ठं ते जगत् आहः अनीश्वरं जगदाहुरनीश्वरं जगत् आहुः अनीश्वरम् अपरस्परसम्भूतं किम् अन्यत् कामहैतुकम् किमन्यत् कामहैतुकम्। असत्यम अप्रतिष्ठम ते जगत आहः अनीश्वरम अपरस्पर संभूतम किम अन्यत् कामहैतुकम्। असत्यम प्रतिष्ठम ते जगदाहुरनीश्वरम अपरस्पर संभूतम किमन्यत् कामहैतुकम्। पदार्थः असत्यम इत्युक्ते असत्यमेव, सत्यं न वदति, सत्यं नास्ति तेषाम् इत्यर्थः असत्यम्। अप्रतिष्ठम् आश्रयरहितं, कुत्रापि एकस्थिरता आश्रयः न भवति। ते असुरगुणयुक्ताः, तादृशाः जनाः एव असुरगणयुक्ताः। जगत् आहुः एवमेव जगत् कथयन्ति। अनीश्वरम् ईश्वररहितम्, अनीश्वरम् इत्युक्ते ईश्वररहितम्। अपरस्परसम्भूतं केवलं स्त्री पुरुष संयोगेन उत्पन्नाः। किम् अन्यत् एतद् विहाय कामहैतुकं, केवलं काममेव अत्र हेतुः, काममेव अत्र कारणम् इति पदानाम् अर्थः। अन्वयः ते आहुः, ते कथं वदन्ति? जगत् अप्रतिष्ठमस्ति, असत्यम् अनीश्वरम् अपरस्परसम्भूतं कामहैतुकम् एव अन्यत् किम् इति तेषाम् अभिप्रायः भवति। तात्पर्यम् असुरगुणयुक्ताः कथयन्ति। ते कथं वदन्ति इति वदति। लोकः तावत् प्रतिष्ठारहितम् ईश्वररहितं सत्यरहितं च, तेषां मतानुसारं लोकः केवलं स्त्री पुरुष संयोगार्थम् एव। अनेन एव क्रमेण लोकः अग्रे गच्छति। एतत् सर्वमपि कामहेतुकम् अस्ति इति वदन्ति। अग्रे गच्छति केवलं, केवलम् इति न, केवलं कामहेतुकम् एव। एतत् सर्वं किम् अन्यत् किम् अस्ति? एतत् सर्वं कामहेतुकमेव अस्ति। सम्पूर्णं जगत् केवलं कामहेतुकम् एव अस्ति इति ते वदन्ति। ते किं किं वदन्ति किञ्चित् स्पष्टता निमित्तं भाष्ये भगवत्पादैः किम् उच्यते इति वदामि। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम्। भाष्ये भगवान् वदति असत्यं यथा वयम् अनृतप्रायाः, असत्यम् इत्युक्ते जनाः सर्वे
इत्युक्ते कापट्टियुक्ताः भवन्ति। तादृशरीत्या पश्यतु, असत्यं यथा वयं वयम् अनृतप्रायाः तदा इदं जगत् सर्वम् असत्यम्। ते असत्यवादिनः भवन्ति। ते कथं तादृशं सर्वं किं चिन्तयन्ति? सर्वं समस्तं लोकमपि असत्यात्मकम् इति ते चिन्तयन्ति। अनन्तरं पश्यतु, असत्यं यथा वयम् अनृतप्रायाः तथा इदं जगत् सर्वम् असत्यम् इति एकः अभिप्रायः। अनन्तरम् अप्रतिष्ठं च न अस्य धर्माधर्मौ प्रतिष्ठा। एतस्य प्रतिष्ठा कुत्रापि न भवति। इत्युक्ते धर्माधर्मौ, धर्मकार्ये एव एतत् प्रतिष्ठितम् इति वेदाः वदन्ति, किन्तु तादृशं किमपि नास्ति इति तेषां चिन्तनम्। अतः अप्रतिष्ठमस्ति इति वदन्ति। इति ते असुराः जनाः जगत् आहुः। एवम् असुरजनाः जगत् विषये कथयन्ति। अनीश्वरम् इत्यपि ते वदन्ति। न च धर्माधर्म व्यपेक्षकः अस्य शासिता ईश्वरो विद्यते इति, अतः अनीश्वरं जगत् आहु। ते किं वदति? ईश्वरः इति धर्माधर्मपालनाय तादृशी एक शक्ति अस्ति इत्यपि ते न अङ्गीकुर्वन्ति। ते तादृशमेव तेषाम् अभिप्रायः। इत्युक्ते असत्यम् इति वदति, इत्युक्ते कापट्टियुक्ताः ते, तादृशमेव सर्वलोकमपि असत्यात्मकम् इति तेषाम् अभिप्रायः। अप्रतिष्ठितम् इति ते वदन्ति। तस्य कः अर्थः? धर्माधर्मेषु अधिष्ठितमेव एतदिति सत्यविचारः, किन्तु ते तद् न अङ्गीकुर्वन्ति। तस्मात् अधिष्ठानरहितमेव एतदिति वदति। लोकविषये तेषाम् अभिप्रायः। तृतीयः अभिप्रायः कः अस्ति? अनीश्वरम् इति वदति। धर्माधर्मव्यवस्थानुसृतं लोकशासनार्थम् ईश्वरः अस्ति इति वयं वदामः, किन्तु आसुरिकप्रकृति येषाम् अस्ति ते वदन्ति तादृश एक ईश्वरः किमपि नास्ति। तेन कारणेन लोकम् अपि अनीश्वरमस्ति इति तेषाम् अभिप्रायः। त्रिविधं तेषां वदन्ति। असत्यम् इति वदन्ति, अप्रतिष्ठितम् इति वदन्ति, अनीश्वरम् इति वदति। किमर्थम् असत्यं? यथा वयम् अनृतप्रायाः तदा इदं जगत् सर्वम् असत्यम् इति तेषाम् अभिप्रायः। अप्रतिष्ठम् इति किमर्थं वदति? अस्य धर्माधर्मौ प्रतिष्ठा भवेत्, अतः धर्माधर्मौ प्रतिष्ठा इति किमपि नास्ति इति चिन्तनेन अप्रतिष्ठं च इति ते असुराः जनाः जगत् आहुः। अनन्तरम् अनीश्वरम् इति वदति। किमर्थम् अनीश्वरम् इति वदति? न च धर्माधर्म व्यपेक्षकः अस्य शास्ता ईश्वरोऽपि नास्ति, विद्यते न विद्यते इति, अतः अनीश्वरम् इति वदति। अनीश्वरम्, अनन्तरम् असत्यम्, अप्रतिष्ठितम् इति त्रयं तेषाम् अभिप्राये। अनन्तरं किं वदति? किंच अपरस्परसम्भूतं कामप्रयुक्तो स्त्री पुरुषो अन्योन्य संयोगात् जगत् सर्वं सम्भूतं। तेषां चिन्तनं किमस्ति? अन्योन्य संयोगेन काम कारणेन कामप्रयुक्तैः स्त्री पुरुषैः तेषां संयोग कारणेन एव समग्र लोकस्य उद्भवः। कामं विना अन्य कारणं किम् इति ते पृच्छन्ति। कामहेतुकमेव, कामहैतुकं कामकारणेन एव एतादृश सम्बन्धः भवति। अन्यत् किमपि सम्बन्धस्य कारणं नास्ति। तस्मात् जगतः अपि अन्य कारणं किमपि नास्ति।
जगत् निमित्तं धर्मः अधर्मः इत्यादि अदृष्टकारणानि किमपि नास्ति। जीविनां काम एव तस्य कारणम् इति ते वदन्ति। एतादृशाः के भौतिकवादिनः तेषां विषये एव अत्र वदति। किं किं वदति? किञ्च अपरस्परसम्भूतं कामप्रयुक्तयोः स्त्रीपुरुषयोः अन्योन्यसंयोगात् जगत् सर्वं सम्भूतम् इति तेषाम् अभिप्रायः। किम् अन्यत् कामहैतुकम्? कामहैतुकम् एव कामहैतुकम् किल? कामहेतुकम् एव कामहैतुकम्। किम् अन्यत् जगतः कारणं? न किञ्चित् अदृष्टं धर्माधर्मादि धर्म अधर्मादि कारणान्तरं विद्यते जगतः। काम एव प्राणिनां कारणम् इति लोकायति दृष्टिः इयम्। एतेषां दृष्टिः तादृशरीत्या अस्ति। आसुरिक प्रकृति भवति चेत् तेषां चिन्तनं किं किम् अस्ति? जगतः एवं सृष्टिनिमित्तं वा जगत् एवं तिष्ठति इत्यस्य कारणं सर्वं काम एव अस्ति। न धर्मः इति अधर्मः इति तादृश किमपि नास्ति। एतस्य पालनाय ईश्वरः इति एकः सङ्कल्पः तदपि नास्ति इति तेषाम् अभिप्रायः। एकवारं भाष्यं पठामि, तदानीम् अर्थावगमनं भवति वा इति पश्यतु। असत्यं यथा वयम् अनृतप्रायाः तथा इदं जगत् सर्वम् असत्यम्। अप्रतिष्ठं च न अस्य धर्माधर्मौ प्रतिष्ठा, अतः अप्रतिष्ठं च। असत्यं किम् इति उक्तम्, अप्रतिष्ठं किम् इति उक्तम्। इति ते असुराः जनाः जगत् आहुः। अनन्तरं किं वदति ते? अनीश्वरं न च धर्माधर्म व्यपेक्षकः अस्य शासिता ईश्वरो विद्यते इति अतः अनीश्वरं जगत्। धर्माधर्म शासनार्थम् एक ईश्वरः इति किमपि नास्ति, तस्मात् अनीश्वरम् इत्यपि उक्तवन्तः। पुनः किम् अस्ति एतत् सर्वम् इति तेषाम् अभिप्रायः किम्? किञ्च अपरस्परसम्भूतं कामप्रयुक्तो स्त्रीपुरुषयोः अन्योन्यसंयोगात् जगत् सर्वं सम्भूतम्। किमन्यत् कामहैतुकं? कामहेतुकमेव कामहैतुकं। किमन्यत् जगतः कारणं? न किञ्चित् अदृष्टं धर्माधर्मादि कारणान्तरं विद्यते। जगतः काम एव प्राणिनां कारणम् इति लोकायतिक दृष्टि इयम्। लोकायतिक इत्युक्ते भौतिकवादिनां दृष्टि एव एवं भवति इति तस्मिन् श्लोके वदति। असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् इति श्लोकार्थः। नवम श्लोकं पठामः। एतां दृष्टिमवैष्टभ्य नष्टात्मानोऽल्पबुद्धयः अकारस्य किञ्चित् अर्ध अकारस्य उच्चारणं तत्र अस्ति। नष्टात्मानोऽल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः। प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः। एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः। किं वदति अत्र? एतादृश अभिप्राये एव स्थित्वा तादृश स्वभावेन
ലോക ശത്രവः ते बुद्धिहीनाः उग्रकर्मणि इत्युक्ते असमीचीनकार्येषु जगतः नाशविषयेषु धर्मविषये बोधः नास्ति इति कारणेन ते तादृशाः भवन्ति इति अर्थः। पश्यामः विवरणरीत्या। एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः। अत्र पश्यतु, एतां दृष्टिम् अवष्टभ्य नष्टात्मनः अल्पबुद्धयः नष्टात्मनः अल्पबुद्धयः प्रभवन्ति उग्रकर्माणः प्रभवन्त्युग्रकर्माणः क्षयाय जगतः अहिताः जगतो हिताः। एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः। एतां दृष्टिम् अवष्टभ्य नष्टात्मानः अल्पबुद्धयः प्रभवन्ति उग्रकर्माणः क्षयाय जगतः अहिताः। एतामित्येव दृष्टिं मिथ्याज्ञानात्मकं दर्शनम् इत्यर्थः। अत्र एतां दृष्टिम् इत्युक्ते कीदृशी दृष्टि? मिथ्याज्ञानात्मकं दर्शनं, तेषां मिथ्याज्ञानात्मिका दृष्टि। अवष्टभ्य तस्य अवलम्बनं कृत्वा इत्यर्थः। नष्टात्मनः तेषाम् आत्मा एव नष्टं भवति इत्युक्ते स्वभावः नष्टः अभवत् तेषाम्। अल्पबुद्धयः ते कीदृशाः? मन्दबुद्धयः ते। प्रभवन्ति ते एवं समर्थयन्ति, एवं ते कथयन्ति। उग्रकर्मणः अथवा एवं सर्वं कर्तुं ते शक्नुवन्ति। किं कर्तुं? क्रूरकर्मानुष्ठातारः। वयं यदा पुराणानि पठामः तत्र सर्वं वयं द्रष्टुं शक्नुमः। एवं यद्यद् पूर्वम् उक्तम्, ईश्वरः इति एका शक्तिः नास्ति इति चिन्तनं, धर्मविषये चिन्तनमेव नास्ति किल, त्रीणि कार्याणि गतश्लोके उक्तवन्तः किल, तत्सर्वं भवति चेत् ते क्रूरकृत्येषु व्यापृताः भवन्ति। वयं सर्वेपि किमर्थम् उत्तमं जीवनं नयामः? धार्मिकचिन्तनम् अस्मासु भवेत्, ईश्वरीयचिन्तनम् अस्मासु भवेत्। तदा तादृश कार्याणि भवन्ति चेत् वयम् अहङ्कारयुक्ताः न भवन्ति। सर्वम् अहमेव इति चिन्तनं न भवति। सर्वत्रापि विनयः, सर्वसत्त्वगुणयुक्ताः कीदृशाः भवन्ति तत्सर्वम् अस्माकं स्वभावरूपेण भवति। किन्तु आसुरिकप्रकृतियुक्ताः ये सन्ति तेषां तत्सर्वं न भवति। तस्मात् ते उग्रकर्मणः भवन्ति। उग्रकर्माणः इत्युक्ते क्रूरकर्मानुष्ठानं ये ते कुर्वन्ति। क्षयाय तत् किमर्थं भवति? नाशार्थं भवति। जगतः अहिताः इत्युक्ते समग्रजगतः अपि अहितमेव ते कुर्वन्ति। निन्दा स्वभावात्मकाः, सर्वस्यापि निन्दनं कुर्वन्ति। अस्माभिः अपि चिन्तनीयम्, अस्माकम् अन्तरङ्गे सदा सर्वदा सर्वस्यापि निन्दनं करोति चेत्, तादृशस्वभावः अस्ति चेत् सर्वदा अनृतकथनम्, असत्यकथनं
वयं कुर्मः चेत् अधार्मिकविषयेषु अस्माकं प्रवृत्तिः भवति चेत् ईश्वरीयविचारः नास्ति चेत् धर्मबोधः नास्ति चेत् इत्युक्ते एतत् सर्वम् आसुरिकप्रकृतिः अस्ति एतत् सर्वं तत्सर्वमेव अस्मासु वर्तते चेत् अस्माकम् अन्तरङ्गे आसुरिकता अस्ति इति अस्माभिः अवगन्तव्यम् तस्य परिमार्जनाय प्रयत्नः करणीयः तदर्थमेव एतत् पाठयन्ति ते एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवत्युग्रकर्माणः क्षयाय जगतो हिताः अन्वयः कथं भवति एतां दृष्टिम् अवष्टभ्य नष्टात्मनः अल्पबुद्धयः अहिताः उग्रकर्मणः जगतः क्षयाय प्रभवन्ति ते प्रभवन्ति किमर्थं प्रभवन्ति क्षयाय कस्य क्षयाय जगतः क्षयाय प्रभवन्ति केन कारणेन कथम् उग्रकर्मणः अहिताः उग्रकर्माणः जगतः क्षयाय प्रभवन्ति के अल्पबुद्धयः नष्टात्मनः ते आहत्य पश्यतु एतां दृष्टिम् अवष्टभ्य एतादृशदर्शनं भवति तेन कारणेन नष्टात्मनः अल्पबुद्धयः अहिताः उग्रकर्माणः जगतः क्षयाय प्रभवन्ति सामान्य तात्पर्यं किम् एवं दृष्टियुक्ताः एवम् इत्युक्ते आसुरिक दृष्टियुक्ताः पूर्वश्लोकेषु यद् वर्णितं तादृश चिन्तनं ये कुर्वन्ति ते मनुष्याः जगतः हितार्थं किम् अपि न कुर्वन्ति ते जगतः क्षेमाय किमपि कार्यं न कुर्वन्ति हितार्थं किमपि न कुर्वन्ति ते तावत् क्रूराः भूत्वा तेषां प्रवृत्तिद्वारा लोकनाशमार्गे अग्रे गच्छन्ति ते सर्वत्र नाशयुक्तकार्याणि एव कुर्वन्ति विनाशः एव तेषां स्वभावः तादृश उग्र कर्म एव ते तेषां जीवने कुर्वन्ति तस्मात् आसुरिक बुद्धि परिवर्तनीया अस्माकम् अन्तरङ्गे अपि आसुरिक चिन्तनानि सन्ति चेत् अस्माभिः अपि तस्य परिवर्तनं करणीयम् इति वदति अत्र किञ्चिदेव शाङ्करभाष्यमस्ति तदपि दृष्ट्वा वयं स्थगयामः एतां दृष्टिम् अवष्टभ्य इत्युक्ते आश्रित्य नष्टात्मानो इत्युक्ते नष्टस्वभावाः विभ्रष्टपरलोकसाधनाः अल्पबुद्धयः विषया अल्पा एव बुद्धिः येषां ते एव के अल्पबुद्धयः इति उक्तवन्तः ते अल्पबुद्धयः प्रभवन्ति किमर्थं ते प्रभवन्ति इति वदति ते किमर्थम् उद्भवन्ति ते किं कुर्वन्ति उग्रकर्माणः इत्युक्ते क्रूरकर्माणो हिंसात्मकाः क्षयाय जगतः प्रभवन्ति इति सम्बन्धः जगतः अहिताः शत्रवः इत्यर्थः ते जगतः सम्पूर्णशत्रवः भवन्ति एतस्य समग्रप्रपञ्चस्य विनाशाय एव ते प्रयत्नं कुर्वन्ति तस्य कारणानि एव उक्तवन्तः पूर्वं किं किं तेषां चिन्तनं तादृशमेव अस्ति तेषां समीपतः उग्रप्रवृत्तिः नष्टप्रवृत्तिः क्रूरकर्म किमर्थं भवति ते सर्वविधकार्याणि नष्टं कर्तुम् इच्छन्ति तेषां स्वभावविषये किं वदं असमीचीनस्वभावः तेषां दुष्टस्वभावयुक्ताः भवन्ति ते एतत् परलोके अपि
नष्टार्थमेव भवति, ते अल्पबुद्धिनः एव भवन्ति, ते भौतिकविषयेषु तल्पराः एव, तेषां बुद्धि बहु परिमितमस्ति इति कारणेन क्रूरकृत्येषु ते व्यापृताः भवन्ति, धर्माधर्मबोधः तेषां न भवति। तेषां कारणेन समग्र लोकस्य समग्र भुवनस्यापि नाशः भवति। एते एतस्य जगतः शत्रवः भवन्ति इति भगवान् अत्र भाष्ये अपि विवरणं करोति। एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। जगतः अहितं कर्तुं क्षयाय एव तेषां प्रवृत्तिः भवति इति भगवतः कथनम्। अत्र वयं स्थगयामः अद्य। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः। प्रभातं। धन्यवादाः। सुप्रभातं। शुभदिनं शुभरात्रि सर्वं भवतु। धन्यवादः। धन्यवादः। नमस्ते नमस्ते। धन्यवादः महोदय। मिलामः। लता भगिनी कुत्र अस्ति? तिरुचि वा? चेन्नै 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 मध्ये अस्ति वा? चेन्नै मध्ये मडिपाकं प्रदेशे अस्मि। उत्तमं भगिनि, सम्यक्। मिलामः भगिनि। मिलामः। नमस्ते महोदय, नागराज वदामि। नागराज जी नमस्ते। शुभ दिनम। इंडिया में शुभरात्रि, अमेरिका में अमेरिका जनाः शुभरात्रि एव। निद्रां कुर्वन्तु। गीतां विचिन्त्य गीतां विचिन्त्य निद्रां कुर्वन्तु, तदा उत्तमोत्तम अनुभवाः भवन्ति। गीतां पीत्वा गीतां शृणोति, निद्रा न भवति। न भवति वा? उत्तमं। देव पूजामि। उत्तमं महोदय। संस्कृत ओके। नमस्ते महोदय। अग्रिमवर्गे मिलामः। नमस्ते। धन्यवादः। धन्यवादाः।